सिन्धूरारुणकान्तिमब्जवसतिं सौन्दर्यवारान्निधिं कोडीराङ्गदहारकुण्डलकडीसूत्रादिभिर्भूषितां हस्ताब्जैर्वसुपात्रमब्जयुगलादर्शौ वहन्तीं पराम् आविदां परिचारिकाभिरनिशं ध्यायेत् प्रियां शार्ङ्गिणः श्रीदेवी प्रथमं नाम द्वितीयमृदोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पञ्चमं विष्णुपत्नी च षष्ठं श्रीवैष्णवी दधा सप्तमं तु वररुहा ह्यष्टमं हरिवल्लभा नवमं शार्ङ्गिणी प्रोक्ता दशमं देवदेविया, एकादशं महालक्ष्मीः द्वादशं लोकसुन्दरी सिन्दूरारुणकान्तिमब्जवसतिं सौन्दर्यवारान्निधिं कोडीराङ्गदहारकुण्डलकडीसूत्रादिभिर्भूषिताम् हस्ताब्जैर्वसुपात्रमब्जयुगला दर्शौ वहन्दीं पराम् आवीदां परिचारिकाभिरनिशं ध्याये प्रियां श्रीदेवी प्रथमं नाम द्वितीयमृदोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पञ्चमं विष्णुपत्नी च षष्ठं श्रीवैष्णवी दधा सप्तमं तु वरारोहा ह्यष्टमं हरिवल्लभा नवमं शार्ङ्गिणी प्रोक्ता दशमं देवदेव्या एकादशं महालक्ष्मी द्वादशं लोकसुन्दरी श्रीदेवी प्रथमं नाम द्वितीयमृदोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पञ्चमं विष्णुपत्नी च षष्ठं श्रीवैष्णवी तधा सप्तमं तु वरारोहा ह्यष्टमं हरिवल्लभा नवमं शार्ङ्गिणी प्रोक्ता दशमं देवदेविया, एकादशं महालक्ष्मीः द्वादशं लोकसुन्दरी श्रीदेवी प्रथमं नाम द्वितीयममृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पञ्चमं विष्णुपत्नी च षष्ठं श्रीवैष्णवी तधा सप्तमं तु वरारोहा ह्यष्टमं हरिवल्लभा नवमं शार्ङ्गिणी प्रोक्ता दशमं देवदेविया एकादशं महालक्ष्मी द्वादशं लोकसुन्दरी श्रीदेवी प्रथमं नाम द्वितीयममृदोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पञ्चमं विष्णुपत्नी च षष्ठं श्रीवैष्णवीदधा सप्तमं तु वरारुहा ह्यष्टमं हरिवल्लभा नवमं शार्ङ्गिणी प्रोक्ता दशमं देवदेव्या एकादशं महालक्ष्मी द्वादशं लोकसुन्दरी श्रीदेवी प्रथमं नाम द्वितीयममृतोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पञ्चमं विष्णुपत्नी च षष्ठं श्रीवैष्णवी तधा सप्तमं तु वरारोहा ह्यष्टमं हरिवल्लभा नवमं शार्ङ्गिणी प्रोक्ता दशमं देवदेविया एकादशं महालक्ष्मी द्वादशं लोकसुन्दरी श्रीदेवी प्रथमं नाम द्वितीयमृदोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पञ्चमं विष्णुपत्नी च षष्ठं श्रीवैष्णवीदधा सप्तमं तु वरारुहा ह्यष्टमं हरिवल्लभा नवमं शार्ङ्गिणी प्रोक्ता दशमं देवदेविका एकादशं महालक्ष्मी द्वादशं लोकसुन्दरी श्रीदेवी प्रथमं नाम द्वितीयममृदोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पञ्चमं विष्णुपत्नी च षष्ठं श्रीवैष्णवी सप्तमं तु ह्यष्टमं हरिवल्लभा नवमं शार्ङ्गिणी प्रोक्ता दशमं देवदेविया एकादशं महालक्ष्मी द्वादशं लोकसुन्दरी श्रीदेवी प्रथमं नाम द्वितीयमृदोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पञ्चमं विष्णुपत्नी च षष्ठं श्रीवैष्णवी दधा सप्तमं तु वरारुहा ह्यष्टमं हरिवल्लभा नवमं शार्ङ्गिणी प्रोक्ता दशमं देवदेव्या एकादशं महालक्ष्मी द्वादशं लोकसुन्दरी श्रीदेवी प्रथमं नाम द्वितीयमृदोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पञ्चमं विष्णुपत्नी च षष्ठं श्रीवैष्णवी दधा सप्तमं तु वरारोहा ह्यष्टमं हरिवल्लभा नवमं शार्ङ्गिणी प्रोक्ता दशमं देवदेविया एकादशं महालक्ष्मीः द्वादशं लोकसुन्दरी श्रीदेवी प्रथमं नाम द्वितीयमृदोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पञ्चमं विष्णुपत्नी च षष्ठं श्रीवैष्णवी दधा सप्तमं तु वरारोहा ह्यष्टमं हरिवल्लभा नवमं शार्ङ्गिणी प्रोक्ता दशमं देवदेविया, एकादशं महालक्ष्मी, द्वादशं लोकसुन्दरी श्रीदेवी प्रथमं नाम द्वितीयमृदोद्भवा तृतीयं कमला प्रोक्ता चतुर्थं चन्द्रशोभना पञ्चमं विष्णुपत्नी च षष्ठं श्रीवैष्णवी तधा सप्तमं तु वरारोहा ह्यष्टमं हरिवल्लभा नवमं शार्ङ्गिणी प्रोक्ता दशमं देवदेविया एकादशं महालक्ष्मी द्वादशं लोकसुन्दरी